Subscribe and share my channel Sudarsana. ప్రదోష స్తోత్రాష్టకము. సత్యం బ్రవీమి పరలోకహితం బ్రవీమి సారం బ్రవీమి ఉపనిషద్ధృదయం బ్రవీమి సంసారమల్బణమసారమవాప్యజంతోః సారోऽయమీశ్వరపదాంబురుహస్య సేవా येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा स्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकळत्रपुत्रा सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजा स्थालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवं गीतमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणांश्च येऽन्ये त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्यो धनान्ये हरिपद्मजाज्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयोनिन्येन यज्ञाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् शरणं यातु शङ्करम् इति श्रीस्कान्दपुराणे ब्रह्मखण्डे तृतीये ब्रह्मोत्तरखण्डे षष्ठोऽध्याये सैण्डिल्यकृतप्रदोषस्तोत्राष्टकं सम्पूर्णम्. Subscribe and share my channel Sudarsana.